हरे कृष्ण पंचमाध्याय कर्म संन्यास योगा अर्जुन वाच संन्यासं कर्मणं कृष्ण पुनर्योगं च संससि यच्छ्रेया एतया एकं तन्मे ब्रूहि सुनिश्चितम्। श्री भगवान वाच संन्यासः कर्मयोगं च निःश्रेयस्करावुः तयस्तु कर्म संन्यासात् कर्मयोगः विशेष्यते। ज्ञेयस्य नित्यसंन्यासी यो न दृष्टि न काङ्क्षति निर्गन्धो हि महाबाहो सुखं बन्धत् प्रमुच्यते। शङ्खयोग पृथक्बाला प्रवदन्ति न पण्डितः एकामवस्थितं सम्यक् उभयर्विन्दते फलम्। यत्संख्यः प्राप्यते स्थानं तत् योगादपि गम्यते एकं शङ्खं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमप्यं योगतः युगायुक्ता मुनिर्ब्रह्मा नाचिरेण अधिगच्छति। युगायुक्ता विशुद्धात्म्या विजिदात्मा चित्तेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तमन्यत्यत्यवित् पश्यन् श्रीणन् स्पृशन् जिघ्रन् अश्नन् गच्छन् शपन् शशन् प्रलोभन् विसृजन् गृहन् उन्मिषन् निमिषन् अपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्ते इति धारयन्। ब्रह्मणर्हाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्र इदं तस्यः। कायेन मनसा भूत्वा केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा शुद्धये। युक्ता कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फलेषु त्यक्त्वा निबध्यते। सर्वकर्माणि मानसा संन्यासस्ते सुखं वसि न बोधारे पुरे देहि नैव कुर्वन् कारयन्। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभु न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। न दलते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेन वृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तद्ज्ञानं येषां नशीतमात्मनं तेषाम् आदित्यवज्ज्ञानं प्रकाशयति तत्परम्। तद्बुद्धायस्तदात्मानं तन्निष्ठा तत्परायणः गच्छन्तः पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः। विद्या विनय सम्पन्ने ब्रह्मण्ये गविहस्तिनि स्नि चैव सपाके च पण्डितः समदर्शिनः। इहैव त्यजितं सर्गं त्येषां समस्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मनिहितः स्थितः। न परिशप्यं प्राप्य नादिजप्राप्य च प्रियं स्थिरबुद्धिरसंमूढ ब्रह्मविद् ब्रह्मनिहितः स्थितः। वाच्यस्पर्शेषु शतात्मानं विन्दत्तात्मनि सुखं स ब्रह्मयोगयुक्तात्मा सुखमश्नायमुष्णुते। ये हि संस्पर्शो च भोगा दुःखाय नय एव ते अत्यन्तावन्त कुन्तेय न तेषु रमते बुधौ।
शक्नोति वयशुरुं प्राक शरीर विमोक्षणात् कामक्रोधाद्भवं वेगं सा युक्ता सा सुखी नरः या अन्तसुखान्तरं तथा यन्तजतीवः स योगी ब्रह्मनिर्वाणं ब्रह्मभूताधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषक्षीणकल्मषः छिन्नद्विधा यतात्मानः सर्वभूताहिते रतः कामक्रोधविमुक्तानां योतिनां यतचेतसम् ओहित ब्रह्मनिर्वाणं वर्तन्ते विदितात्मनम् स्पर्शं कृत्वा बहिर्वाचं चक्षुचान्तरे भुवो प्राणाप्राणो समकृत्वा नासावान्तर्चारिण्या यतेन्द्रियमनर्बुद्धिमानिर्मुक्षा प्राणः विगत इच्छा वयक्रोध यत्सदा मुक्त एव स भुक्तारं योगतापसं सर्वलोकं महेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमिच्छति हरे कृष्णा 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 हरे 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 राम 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 हरे हरे इति कृष्ण भावनामय कर्तव्य कर्म विषयक सन्यास कर्म योग नामक श्रीमद् भगवद गीतार पंचम अध्याय श्लोकावली समाप्त। हरे कृष्ण।